श्रीगायत्रीदेवी अष्टोत्तरशतनामानि ॐ श्रीगायत्र्यै नमः ॐ जगन्मात्रे नमः ॐ परब्रह्मस्वरूपिण्यै नमः ॐ परमार्थप्रदायै नमः ॐ जव्यायै नमः ॐ ब्रह्मतेजोविवर्दिन्यै नमः ॐ ब्रह्मास्त्ररूपिण्यै नमः ॐ भव्याय नमः ॐ त्रिकालज्येयरूपिण्यै नमः ॐ त्रिमूर्तिरूपायै नमः ॐ सर्वज्ञायै नमः ॐ वेदमात्रे नमः ॐ मनोन्मन्यै नमः ॐ बालिकायै नमः ॐ तरुण्यै नमः ॐ वृद्धायै नमः ॐ सूर्यमण्डलवासिन्यै नमः ॐ सकारिण्यै नमः ॐ सर्वकारणायै नमः ॐ हंसारूढाय नमः ॐ वृषारूढाय नमः ॐ गरुडारोहिण्यै नमः ॐ सुभायै नमः ॐ शुक्ष्यै नमः ॐ त्रिपदाय नमः ॐ शुद्धायै नमः ॐ स्वशीर्षायै नमः ॐ त्रिलोचनायै नमः ॐ त्रिवेदरूपायै नमः ॐ त्रिविदायै नमः ॐ त्रिवर्गफलदायिन्यै नमः ॐ दशहस्तायै नमः ॐ चन्द्रवर्णायै नमः ॐ विश्वामित्रवरप्रदायै नमः ॐ दशायुधराय नमः ॐ नित्यायै नमः ॐ सन्तुष्टायै नमः ॐ ब्रह्मपूजितायै नमः ॐ आदिशक्त्यै नमः ॐ महाविद्यायै नमः ॐ सुषुम्नाभायै नमः ॐ सरस्वत्यै नमः ॐ चतुर्विंशत्यक्षराज्ञायै नमः ॐ सावित्यै नमः ॐ सत्यवत्सलायै नमः ॐ सध्यायै नमः ॐ राै नमः ॐ सध्याराज्यप्रभाताख्याय नमः ॐ साख्यायनकुलोद्भवायै नमः ॐ सर्वेश्वर्यै नमः ॐ सर्वविद्यायै नमः ॐ सर्वमन्त्राद्यै नमः ॐ अव्यायै नमः ॐ शुद्धवस्त्रायै नमः ॐ शुद्धविद्यायै नमः ॐ शुक्लमाल्यानुलेपनायै नमः ॐ सुरसिन्धुसमायै नमः ॐ सौम्यायै नमः ॐ ब्रह्मलोकनिवासिन्यै नमः ॐ प्रणवप्रतिपाद्यात्तायै नमः प्रणतोद्धरणक्षमायै नमः ॐ जलाञ्जलिसन्तुष्टायै नमः ॐ जलगर्भायै नमः ॐ जलप्रियायै नमः ॐ स्वाहायै नमः ॐ स्वदायै नमः ॐ सुदासंस्थायै नमः ॐ श्रौषड्वौ नमः ॐ सुरव्यै नमः ॐ षोडशकलायै नमः ॐ मुनिबृन्दनिसेवितायै नमः ॐ यज्ञप्रियायै नमः ॐ यज्ञमूत्यै नमः ॐ सुश्रुवाज्यस्वरूपिण्यै नमः ॐ अक्षमालादरायै नमः ॐ अक्षमालासंस्थायै नमः ॐ अक्षराकृत्यै नमः ॐ मधुश्चन्द नमः ॐ स्वच्छन्दायै नमः ॐ छन्दसां निध्यै नमः ॐ अङ्गुलीपर्वसंस्थानायै नमः ॐ चतुर्विंशतिमुद्रिकायै नमः ॐ ब्रह्ममूर्त्यै नमः ॐ रुद्रसिकायै नमः ॐ सहस्रपरमायै नमः ॐ अम्बिकायै नमः ॐ विष्णुहृदयायै नमः ॐ अग्निमुख्यै नमः ॐ शतमध्यायै नमः ॐ शतावरायै नमः ॐ सहस्रदलपद्मस्ताय नमः ॐ हंसरूपायै नमः ॐ निरञ्जनायै नमः चराचरस्तायै नमः ॐ चतुरायै नमः ॐ सूर्यकोटिसमप्रभायै नमः ॐ पञ्चवर्णमुत्यै नमः ॐ ॐत्र्यै नमः ॐ चन्द्रकोटिशुचिस्मिताय नमः ॐ महामायायै नमः ॐ विचित्रांयै नमः ॐ मायाबीजनिवासिन्यै नमः ॐ वि नमः ॐ वि नमः ॐ जगद्दितायै नमः ॐ मर्यादापालिकायै नमः ॐ मान्याय नमः ॐ महामन्त्रफलप्रदायै नमः श्रीगायत्रीदेव अष्टोत्तरशतनामणि